वर्णिकमेव च गीयते इत्यस्मिन् सूत्रे ब्रह्मपुच्छम् इति उपक्रमगत ब्रह्मपदानुसारेण आनन्दमयस्य ब्रह्मसिद्धौ उपसंहारे ततो अन्यत्र प्रयुक्तं ब्रह्मपदं वाचकतया तत्प्रतिष्ठाप्यत्व तत्प्रतिष्ठाप्यत्वनिर्देशयोगे प्रणवे वर्तनीयम् इति भावः। तत्र केषाञ्चित् मते यत्र ब्रह्मपुच्छं प्रतिष्ठाद्य इत्यादिषु ब्रह्म व्यतिरिक्ते यत्र ब्रह्मपदम् आगच्छति ब्रह्मपदं प्रयुक्तं तस्य अर्थः प्रणवः अर्थात् वाच्ये अर्थे तद् स्वीकार्यः। अत्र केचन प्रत्यवस्थिताः ज्ञेते अत्र केचन तेषामयम् आशयः प्रणवे वर्तनीयम् इति कैश्चित् न स्वीक्रियते। किमर्थं न स्वीक्रियते यत् तैः यथासत्यं ज्ञानमनन्तम् इति मन्त्रे व्याख्यातव्येषु आनन्द्यं कारणवाक्यैरुपपाद्यते तथा कोशचतुष्टयरूपा तदवच्छिन्नस्य ब्रह्मणो गुहान्नमयादिवाक्यैः प्रदर्श्यते। जी आनन्द्यं कारणवाक्यैः उपपाद्यते। ये कारणवाक्यं किं? यतो वा इमानि भूतानि जायन्ते अस्यैव नाम कारणवाक्यम्। यतः यथा सत्यज्ञानम् इति मन्त्रे व्याख्यातव्येषु आनन्त्यं कारणवाक्यैरुपपाद्यते तथैव कोशचतुष्टयः तत्र प्राणमय मनोमय अन्नमय प्राणमय मनोमय इति रूपा तदवच्छिन्नस्य ब्रह्मणो गुहा अन्नमयादिवाक्यैः प्रदर्श्यते। ब्रह्मणो गुहा यो वेद निहितं गुहायाम् इति वाक्ये यो वेद निहितं गुहायां सोष्णुते सर्वान् कामान् सा ब्रह्मणा विपश्चिता इति तद्वत् एषु ये हि शब्दब्रह्म एव अस्य अर्थः यत्र ब्रह्मपदं मुख्ये अमुख्ये अर्थे प्रयुक्तं तस्य ब्रह्मपदम् इति तस्य प्रणवेव अर्थः इति तेभ्यः न स्वीक्रियते। तत्र युक्तिः दीयते यथा सत्यं ज्ञानम् इति मन्त्रे व्याख्यातव्येषु आनन्त्यं कारणवाक्यैरुपपाद्यते तथा कोशचतुष्टयरूपा तदवच्छिन्नस्य ब्रह्मणः तदवच्छिन्नस्य ब्रह्मणः ब्रह्मणो गुहान्नमयादिवाक्यैः प्रदर्श्यते। ब्रह्मणः गुहा यो वेद निहितं गुहायां सोष्णुते सर्वान् कामान् सः ब्रह्मणः विपश्चितेति इति वेदवाक्ये यद् गुहापदम् अत्र आगच्छति तत्र अन्नमयादिवाक्यैः गुहा इति प्रदर्श्यते। तथैव सर्वकामावाप्तिरूपं फलमानन्दमीमांसया स्फुटीक्रियते। सर्वकामावाप्तिरूपं किम्? सोष्णुते सर्वान् कामान् सः ब्रह्मणा विपश्चिता। अत्र सर्वकाम अवाप्तिरूपं फलम् आनन्दमीमांसायां स्फुटीक्रियते। श्रोत्रियस्य च कामातस्य तत्र तत्र एकं मानुषम् आनन्दम् आरभ्य प्रजापति आनन्दपर्यन्तं आनन्दस्य या तत्र सातिशयत्वं किञ्चित्कत्वं कादाचित्कत्वं यत् भवति तत्सर्वं श्रोत्रियेण ब्रह्मनिष्ठेन यत् आनन्दं प्राप्यते तस्मिन् सर्वेषामपि आनन्दानां समावेशः जायते। जी एवं गुहामध्ये तदवस्थानस्थलतया निर्दिष्टं परमव्योमापि विशिष्य इदन्तया प्रदर्शनीयम्। गुहामध्ये तदवस्थान अवस्थान अवस्थानस्य अवस्थानस्थलतया तदवस्थानस्थलतया निर्दिष्टं परमव्योममपि विशिष्य इदन्तया प्रदर्शनी। गुहामध्ये यत्किमपि कोशचतुष्टयम् इत्यादिकैः भवति वटत्वागतः कोशचतुष्टयं यत् प्रोक्तं तत्सर्वं गुहामध्ये विशिष्य इदन्तया प्रदर्शनीयम्।
जी तत्प्रदर्शनपरमानन्दमयवाक्यम् तत्र आनन्दमयशब्दस्य वृत्तिः तत्प्रकृतवचने मयट् इति सूत्रे प्राथमिकार्थपरिग्रहेण सूपपादाः तत्प्रकृतवचने मयट् इति सूत्र प्राथमिकार्थपरिग्रहेण सूपपादात् तत्र स्थितं ब्रह्म तु तत्र स्थितं ब्रह्म तु उच्चं प्रतिष्ठा इत्यनेन उच्चं प्रतिष्ठा इत्यनेन अनेन निर्दिश्यते न प्रणवः तत्र प्रणवः ब्रह्मपुच्छं प्रतिष्ठा इत्यनेन न निर्दिश्यते ये प्रणवः केषाञ्चित् मते पञ्चदशीकार मते प्रणवार्थः पंचकोश विवेके अनुसन्धीयते तत् कथं भवति प्रणवस्य प्रणवः भवति अकारः भवति अन्नमयः स्थूलशरीरम् अकारवाच्यः उकारवाच्यः सूक्ष्मशरीरं भवति प्राणमय मनोमय विज्ञानमयः मकारवाच्यः कारणशरीरं भवति आनन्दमयः तो एवं यत्र ब्रह्मशरीरं ब्रह्मपुच्छं प्रतिष्ठा इत्यादि स्थलेषु ब्रह्मपदं प्रणवार्थपरः इति यत् यत् पूर्वपक्षेण साधितं तदत्र निराकृतम् तो अत्र मन्ये तत् पूर्वपक्षः आसीत् इदानीम् उत्तरपक्षः सिद्धान्ताग्रे वक्ष्यते जी बॉबी भट्ट तत्र मार्गे अस्ति स्वामिचरणः पठितुं न नहीं आगतः लॉगिन् तु कृतं किन्तु लागिन् केवलं श्रवणमात्रं आगतः श्रवणार्थमेव मह्यं सूचितं ब्रह्म नश्च श्लोक आनन्दमयविषयः पूर्वपर्यायेषु श्लोकानाम् अवयवी विषयत्वदृष्टेरिति वाच्यम् श्लोके आनन्दमयविषयः पूर्वपर्यायेषु श्लोकानाम् अवयवी विषयत्वदृष्टिरिति वाच्यम् अवयवित्वदृष्टिः तत्र अवयव अवयवी भावः अत्र ब्रह्मणि नास्ति अन्नमयपर्यायश्लोकस्य अन्नादवै प्रजाः प्रजायन्ते इत्यादि अन्नादवै अच्छा अग्रे प्रजायन्ते इत्यादेः अन्नविषयतया तन्नियमः सिद्धेः तद्वद् अवयवी सम्बन्धी यत्किञ्चित् विषयतया तत्पर्याश्लोकतयोपपत्तेश्च पुनः पठ्यताम् अन्नमयपर्यायश्लोकस्य अन्नाद्वै प्रजाः प्रजायन्ते इत्यादेः अन्नविषयतया तन्नियम असिद्धेः तद्वद् अवयवी सम्बन्धितया यत्किञ्चित् विषयतया तत्पर्याय श्लोकतः उपपत्तेश्च न च तत्र स्थितस्य तत्प्रतिष्ठात्वनिर्देशानुपपत्तिः भुवि स्थितस्य पर्वतस्य भूधरत्ववत् स्वशक्तिरूपे परमासने स्थितस्य परब्रह्मणः तत्प्रतिष्ठात्वोपपत्तेः न च एवं न चैवं सति तस्माद्वा इतस्मादित्यादेः कारणवाक्यस्य ब्रह्मत्वविषयत्वे ब्रह्मविषयत्वे तत्प्रतिपादकभूतात्मनिर्धारणस्य आनन्दमये पर्यवसानम् तत्र वाक्यशैली समाप्त्यवगमितं विरुध्येत तस्माद्वा एतस्माद् आत्मनः ये वाक्यस्य शैली वर्तते ईदृशी शैली तत् प्रतिपाद्यकारणभूतात्म निर्धारणस्य आनन्दमये पर्यवसानं कारणवाक्यस्य एवं सति तस्माद्वा एतस्मादित्यादेः कारणवाक्यस्य ब्रह्मविषयत्वे विबाधा न आयाति आनन्दमये पर्यवसानं न भवति तस्माद्वा इति यदि उभयोः कारणवाक्यस्य और पंचभूत परस्य वाक्यस्य उभयोः समन्वयः क्रियते चेत् तत्र आनन्दमये पर्यवसानं भवति अन्नात् तत्र पृथिव्याः पुरुषः अन्नरसम् अन्नमयः रसमयः तत्र अन्नमयम् आरभ्य आनन्दमये पर्यवसानं भवति वाक्यशैली समाप्ति अवगमितं विरुध्येत तत्र वाक्यशैल्या यद अधिगम्यते यत् समाप्यते
तत्र विरोधः समायाति। कथं? न च एवं सति विरोधः न आयास्यति। आनन्दमयविषयत्वे तस्य ब्रह्मानन्त्योपपादनार्थत्वम् एतस्मिन् मते अभ्युपगन्तव्यम्। आनन्दमयविषयत्वे तस्य ब्रह्मानन्त्य उपपादनार्थत्वम् एतस्मिन् मते अभ्युपगन्तव्यम्। एतस्मिन् मते, येषां मते तत्र ब्रह्मप्रतिपाद्यत्वं प्रणवप्रतिपाद्यत्वं नास्ति। सर्वान्तरात्मत्वस्य आनन्दमयम् अतिलङ्घ्य प्रतिष्ठारूपे ब्रह्मणि पर्यवसानं च विरुध्येत इति उभयतः पाशारज्जुरिति शङ्कनीयौ। तो तत्र उभयतः पाशारज्जुः एकः पाशः भवति, उभयतः यथा शिवस्य किं प्रमुञ्चत् त्वं धनवनस्त्वम् आदाय पमंच धन्वनस्त्वमुभयोरात्मयोर्जाम्य वयोः आर्तन्योर्जाम। तो एवं यहाँ भी उभयतः पाशारज्जु प्रसंगः उपतिष्ठति। जी। तो तस्माद् वा एतत् श्रुतिशैली प्रवृत्ता न तु कारणभूतस्य ब्रह्मविषयत्वे। ब्रह्म एकस्तु ब्रह्मविषयः, अपरः ब्रह्म अभिधेयविषयः। ब्रह्मपरत्वः किम्? ब्रह्मपरत्वं ब्रह्मणः एकः तु ब्रह्मपरत्वं, तस्मिन् पक्षेपि बाधः समायाति, पाशारज्जुः इति प्रसङ्गः आयाति। द्वितीये ब्रह्माविधेयपरत्वं, प्रणवपरत्वं। तो एवं सति ब्रह्मविषयत्वे कोशचतुष्टयात्मकगुहा निर्तिशय आनन्दात्मक परमव्योमरूपयोः प्रकारचतुष्टय पर्यङ्करीत्या हार्दपरब्रह्मस्थानयोर्निरूपणार्थमेव तस्माद्वा एतस्मादिति श्रुतिशैली प्रवृत्ता। रोवनं ये श्रुतिशैली नाम वेदे यथा वस्तोः प्रतिपादनं क्रियते, यया शैल्या तस्माद्वा ये कारणवाक्ये यद्वा कोशचतुष्टयात्मकगुहायां निरतिशय आनन्दात्मक परमव्योमरूपयोः यथा प्रकारचतुष्टय पर्यङ्करीत्या, अत्र ये पर्यङ्कविद्या हार्दपरब्रह्मस्थानयोः निरूपणार्थम् एव पर्यङ्कविद्यारीत्या ये पर्यङ्कविद्या यथा ये तत्र ये कौशिकी-ब्राह्मणे पर्यङ्कविद्या वर्तते और द्वितीयः छान्दोग्ये पर्यङ्क बृहदारण्यके पर्यङ्कविद्या वर्तते। जी। तस्माद् वा एतस्मादिति शैली किं प्रवृत्ता। भवति स्वामित्रिणः पर्यङ्कविद्या? पर्यङ्कविद्या तत्र ब्रह्मणः पर्यङ्क यथा आगमिके तु भवन्ति गतास्ते मञ्चत्वं द्रोणहरिरुद्रेश्वरभृताः, अस्यैव वैदिकः पर्यायः वर्तते। हृदयकमले कर्णिकायां पर्यङ्कः भवति, तस्मिन् पर्यङ्के तस्य पर्यङ्कस्य पादचतुष्टयं फलकं भवति, तस्य उपरि ब्रह्म इति नामधेयः उपास्यते। जी। एक पर्यङ्कविद्या कर्मकाण्डे अपि वर्तते। आसन्दी तस्य आरोहणं भिन्नतया भवति, किन्तु अत्र चतुष्टयपर्यङ्करीत्या हार्दपरब्रह्मस्थानीयो हृदये पर्यङ्कं भवति, तस्य पर्यङ्कस्य उपरि परब्रह्मणः स्थानं भवति। तन्निरूपणार्थम् एव तस्माद्वा एतस्माद् श्रुतिशैली प्रवृत्ता। न तु कारणभूतस्यात्मनः सर्वान्तरत्वात् निर्धारयिषया आत्मनः सर्वान्तरत्व निर्दिधारिषया श्रुतिशैली न प्रवृत्ता, किन्तु अग्रे ये प्रकारचतुष्टय पर्यङ्करीत्या हार्दब्रह्मस्थानयोः निरूपणार्थं तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः
आकाशः फलकः और वायुः एकः मंचपादः, वह्निः द्वितीयः पंचपादः, जलं तृतीयं मंचपादः, पृथ्वी एकः अपरः मंचपादः, एवं पादचतुष्टयम् आकाशफलकम् एवं श्रुति शैली वर्तते। तो तत्र कारणभूतस्य आत्मनः सर्वान्तरत्व निर्दिधारिषया एवं न भवति, किन्तु प्रकार चतुष्टय पर्यङ्करीत्या हार्द परब्रह्म स्थानयोः निरूपणार्थम एव ये श्रुतिः कारणश्रुतिः प्रवृत्ता। अन्नमय कोशे सवा एष पुरुष इति कारणभूतात्मवाचक एतत् शब्द समानाधिकरण्यं प्राणमयादिषु तद्वाचकात्म शब्द समानाधिकरण्यं च स्थान निरूपण समये एव तेषु दृष्टिविधानार्थं न तु तेषु तदबुद्ध्यवतारक्रमेण तस्य सर्वान्तरत्व निर्धारणत्वम् इत्युपपत्तेः। तत्र यदि शंका क्रियेत चेत् तत्र सामान्याधिकरण स्थान तत्र सर्वान्तरत्व निर्धारणे का बाधा? सर्वान्तरत्व निर्धारणे सर्वान्तरत्व निर्धारणे बहुतां कः असन्तोषः? तत्र उच्यते न तु सर्वान्तरत्व निर्धारण न तु कारणभूतस्य आत्मनः सर्वान्तरत्व निर्दिधारशैषया। ये सर्वान्तरत्व निर्दिधार ईशायां का आपत्ति भवताम्? अत्र उच्यते आनंदमय विषये तु को आसीत् अत्रैव स्वामी। न तु तेषु तद्बुद्ध्यवतारक्रमेण तस्य सर्वान्तरत्व निर्धारणम् इत्युपपत्तेः। जदवाचक समानाधिकरण्यं च स्थान निरूपण समय एव तत्र आनंदमयम् आत्मा आत्मानम् उपसंक्रम्य प्राणमयम् आत्मानम् उपसंक्रम्य तत्र आत्मशब्दस्य किं प्रयोजनं? तत्र आत्मशब्दस्य आनंदमय विषयत्वे आनंदमय शब्दस्य तत् बुद्ध्यवतारक्रमेण तस्य सर्वान्तरत्व निर्धारणे तदृश्य विधानार्थम न तो तेषु आत्मशब्द समानाधिकरण्यं च स्थान निरूपण समय एव तेषु तदृश्य विधानार्थम आनंदमये प्राणमये मनोमये तत्तत् आत्मदृष्टि विधानार्थम भवति, न तो तेषु तद्बुद्ध्यवतारक्रमेण तत्र सर्वान्तरत्व निर्धारणार्थम इति इत्युपपत्तेः। स्पष्टम्? जी। आनंदमय विषयत्वेपि तद अपृथक सिद्धाश्रयस्य ब्रह्मण एव आनंत्य सिद्धे। तो एवमेव आनंदमयेपि तद बुद्धि अवतार क्रमः स्यात्। सर्वान्तरत्व आनंदमयम् आत्मानम् उपसंक्राम्य इति पदेन आनंदमयस्यपि अतीतत्वं ब्रवीति श्रुते। तो तस्मादिति मंत्र ब्राह्मण प्रकृत ब्रह्म परामर्शी मंत्र ब्राह्मण और प्रकृत ब्रह्म परामर्शी एतस्मात् तस्मादिति तस्माद् वा एतस्मात् आत्मन आकाशः संपन्ने तस्माद् वा एव तस्मादिति मंत्र ब्राह्मण प्रकृत ब्रह्म परामर्शी तस्मात् पदम् एतस्मादिति तदव्यवहित मंत्र मात्र प्रकृत परम व्योम परामर्शी तस्मात् वा एतस्मात् तत्र तस्मात् इति पदेन किं निर्दिश्यते? मंत्र ब्राह्मण प्रकृत ब्रह्म पर अस्य परामर्शः भवति। एतस्मादिति पदेन तद अव्यवहित अस्य पूर्वं यद् मंत्र ब्राह्मण प्रकृत ब्रह्म यस्य परामर्शः पूर्व प्राक्तनेन पदेन भवति तस्य अव्यवहितं तेन अव्यवहित मंत्र मात्र प्रकृत परम व्योम परामर्शे परमे व्योमन् यद्वात्र लिखितं यो वेदनिहितं गुहायां तस्य परामर्शः भवति एतस्मात् उभयोः समानाधिकरण्य भेदोपचारेण। उभयोः समानाधिकरण्यम् अभेदोपचारेण अभेदोपचारश्च
तन्मूलभूत पृथक् सिद्धाश्रयाश्री आश्रयाश्रयी भावद्योतनेन आनंदमय विषय वाक्य कारण विषय वाक्यानां ब्रह्मानंत्योपपादना उपपादन पर्यवसायित्व ज्ञापनार्थम इत्युपपत्तेः। ब्रह्मणो गुहा परम व्योम रूप सर्वांतरत्व गुहायां परमे व्योमन् इति वाक्येन प्रागेव सिद्धेः। एतस्मिन् मते तस्यैव वा एष शारीर आत्मा यः पूर्वस्य इति वाक्यानां सर्वेषामपि ऐक्यरूपेण प्रतिष्ठारूप ब्रह्म विषयतया ततोपि तस्य उक्त सर्वांतरत्व सिद्धेश्च। तस्य सर्वांतरत्व सिद्धिः अन्यथा भी भवति। करो तस्य एष शारीर आत्मा यः पूर्वस्य, अनेन वाक्येन अपि सर्वेषाम् ऐक्यरूपेण नाम समानाधिकरण्येन ऐक्यरूपेण सामानाधिकरण्यम करण्यम और अभेदोपचारेण तस्य ऐक्यम अन्यथा विसिद्ध्यति। एतस्मिन् मते तस्य एष शारीर आत्मा यः पूर्वस्य इति वाक्यानां सर्वेषामपि ऐक्यरूपेण प्रतिष्ठारूप ब्रह्म विषयतया ततोपि तस्य उक्त सर्वांतरत्व सिद्धेश्च अतिरिक्त सर्वांतरत्वस्य तस्माद्वा अग्रे सार्यतां तस्माद्वा एतस्माद् इत्यादेः ब्रह्म विषयत्वाश्रयणेऽपि असिद्धेः मतान्तराश्रयणेऽपि तदसिद्धेश्च। अत्र एकः एकस्तु वर्तते किं नाम नारायणभट्टीयः तैत्तिरीय उपनिषत् तैत्तिरीय ब्राह्मणस्य, अपरः वर्तते शाङ्करभाष्यम्, एकः रामानुजभाष्यं वा वर्तते। तत् सर्वेभ्यः स्वमतानुसारी एव अर्थः प्रतिपादितम्। जी। जगदुभय कारणत्वेन आनंदमयं प्रकृत्य को वाहि एवान्यात् कः प्राण्यात्। तो जगदादि कारणत्वेन आनंदमयं प्रकृत्य आनंदमयम् आरभ्य आनंदमयम् उद्दिश्य को हि एव अन्यात् कः प्राण्यात् यदेष आकाश आनंदो न स्यात् इत्यादि वाक्य इति अत्र आकाश शब्देन तस्य प्रागवर्णित परमव्योम रूपत्व प्रतिपादनं न तु भौताकाश। यद्यपि आकाश शब्दस्य सत्यमन्तत्वाश्रयेण तयोर्वाक्ययोः ब्रह्मपरत्वं सम्भवति। परमे व्योमनि ब्रह्मपुच्छं प्रतिष्ठा इत्यादि नपुंसकलिंग निर्दिष्टस्य ब्रह्मणः तस्यैष एव शारीर आत्मा इति पुल्लिंगेनापि निर्दिष्टतया तत्र स इति एष इति च पुल्लिंगोपपत्तेः। यदि आत्मा निर्दिश्यते तर्हि एष आत्मा तस्य एष एव शारीर आत्मा स आत्मा तत्र पुल्लिंगोपपत्तेः। उभयथा पुल्लिंगः सुसंगतम्। तथापि यदेष आकाश आनंदो न स्यादिति प्रकृतस्यानन्दस्य सैषानन्दस्य मीमांसा इति विचारं प्रस्तुत्य तस्य निर्दशय उत्कर्षाविधाने स एको ब्रह्मणो आनंद इति आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्चन इति च ब्रह्मधर्मत्व प्रतिपादनात् तदनुसारेण आकाश शब्दस्य प्रथमान्तकः। यदेष आकाश आनंदो अत्र आकाशः किं वर्तते प्रथम शब्दः। यद एष आकाश आनंदो न स्यात् द्वितीयः आनंदं ब्रह्मणो विद्वान् ये परमे व्योमनि तत्र परम आकाश इति पदेन आकाश इति पदेन किमभिप्रेतं यद्यपि आकाश शब्दं अन्तत्वाश्रयेण तयोर्वाक्ययोः ब्रह्मपरत्वम् अपि सम्भवति तथापि यदेष आकाश आनंदो न स्यादिति प्रकृतस्यानन्दस्य सैषानन्दस्य मीमांसा भवति इति विचारं प्रस्तुत्य तस्य निर्दिशयोत्कर्षाविधाने स एको ब्रह्मण आनन्दः। तो अत्र परमोत्कर्षस्य उत्कर्षाविधाने इतरात् आनन्दात् आकाशात् परमाकाशस्य अत्र वैशिष्ट्यं ज्ञापयितुं भवति ब्रह्मपरत्वम्। जी।
यद्वा ब्रह्मपरत्वे सति एव आकाशस्य परमाकाशस्य वैशिष्ट्यं भवति। इतरात् आकाशात् वैशिष्ट्यं भवति। ब्रह्मधर्मत्वप्रतिपादनात् तदनुसारेण आकाशशब्दस्य प्रथमान्तता सर्वनाम्ना आनन्दमयपरतया च अवसीयते। अत्र एकः मुख्यत्वपक्षद्वये अत्र प्रसज्यतः। मुख्यत्वपक्षे उपसेदुषे भृगवे आणि प्रथमान्तता सर्वनाम्ना सर्वनाम्नाम् आनन्दमयपरता च अवसीयते। न च भृगुवल्युक्तानन्दवत् इहापि सो कामयति इत्यादिना जगत्कारणत्वेन उक्त आनन्दो ब्रह्म इति शङ्कनीय। दृष्टान्तः आसीत् अस्मिन् विषये कश्चित् दृष्टान्तः नास्ति। यद्यपि श्रुति इत्यस्मिन् लौकिकदृष्टान्तः अनपेक्षा भवति श्रुतिः, तथापि केषाञ्चित् मते पुराणेतिहासेभ्यः समन्वयः क्रियते। दृष्टान्तसिद्धेः अर्थात् वेदानुकूल पुराण इतिहासादिषु अनुपलम्भात् दृष्टान्तः सिद्धिः। तत्राप्यानन्दस्य सैषा भार्गवी विद्या इत्यादि वाक्यशेषानुसारेण परमव्योमरूप आनन्दपरत्वात् न च ब्रह्म जिज्ञासया उपसेदुषे भृगवे यतो वा इत्यादि जगत्कारणलक्षणमुखेन उपदिष्टं ब्रह्म आनन्द इति निर्धारितम् इति तत्र आनन्दो ब्रह्मेति व्यजानात् इत्यादिना पूर्वोपाक्येन प्रतिपन्नत्वात्। अत्र ब्रह्म जिज्ञासया उपसेदुषः भृगुर्वै वारुणिः पितरं भृगुर्वै वारुणिः पितरम् उपससार अधीहि भगवो ब्रह्मेति एतावता जिज्ञासा भवति। तो उपसदनं तत्र अधीहि भगवो ब्रह्मेति जिज्ञासया उपसेदुषे भगवै भृगुः ब्रह्मजिज्ञासया उपसन्नः स्वपितरं वरुणं प्रति। तर्हि सर्वान्ते लिखितं सैषा वारुणी भार्गवी वारुणी विद्या यतो वा इत्यादि जगत्कारणलक्षणमुखेन उपदिष्टं ब्रह्म आनन्द इति निर्धारितम् इति तत्र आनन्दो ब्रह्मेति व्यजानात् आनन्दाध्येव खल्वानि भूतानि जायन्त इत्यादिना ततः पूर्ववाक्येन प्रतिपन्नत्वात्। एतावता मुख्यत्वपक्षः प्रतिपाद्यते। तदनुसारेण गौडद्रविडयोरेव ब्रह्मविद्या प्रतिष्ठा इति पस्थेषु विद्वत्सु प्रतिष्ठितायाः विद्यायाः तत्र प्रतिष्ठितत्व उक्तिवत् परमव्योमस्ते ब्रह्मणि प्रतिष्ठिताया विद्यायाः परमे व्योमनि प्रतिष्ठितत्वोक्ति यो जानीयेत इति वाच्यम्। तत्र उदाहरणं किं? गौडद्रविडयोरेव ब्रह्मविद्या प्रतिष्ठिता। अन्यत्र गौडद्रविडयोरेव ब्रह्मविद्या प्रतिष्ठिता इति तत्स्थेषु विद्वत्सु प्रतिष्ठिता। तत्र गौडद्रविडयोः ब्रह्मविद्यायाः प्रतिष्ठा तत्स्थेषु विद्वत्सु प्रतिष्ठिताया तत्स्थिताः ब्रह्मविद्यायां प्रतिष्ठिता ये विद्वांसः ये प्रायशः गौड़ इत्यनेन गौडपादाचार्याणां निर्देशः भवति, द्रविड इत्यनेन शङ्करभगवत्पूज्यपादानां निर्देशः भवति। उभयोरेव ब्रह्मविद्यायाः प्रतिष्ठा इत्यादिवत् तत्र प्रतिष्ठितत्वोक्तिवत् परमे व्योमनि ब्रह्मणि प्रतिष्ठिताया ये गौडद्रविडयोरेव ब्रह्मविद्या प्रतिष्ठा इति उदाहरणं दीयते। तद्वत् इहापि ब्रह्मणि प्रतिष्ठिताया विद्यायाः परमे व्योमनि प्रतिष्ठितत्वोक्ति योजनीया इति वाच्यम्। केवलं सम्पूर्णम् अस्य ब्रह्मानन्दवल्ली यद्वा किम् अस्य भृगुवल्ली तत्सर्वम् उपस्थितं स्यात् चेत् तर्हि अस्य अर्थः
सम्यक्तया लगति। जी। तो भृगुवल्याः प्रतिष्ठितत्वस्य अधिभगवो ब्रह्म इत्यादुपक्रमतः प्रतीतेश्च ब्रह्मणि भृगुवल्याः प्रतिष्ठितत्वस्य तत्र एवं कथं प्रतीयते ब्रह्मणि भृगुवल्याः प्रतिष्ठितत्वं तो अधीः भगवो ब्रह्म इत्यादि उपक्रमतः प्रतीकेश्च तत्र उपक्रमः क्व भवति अधीः भगवो ब्रह्म इत्येव तत्र उपक्रमः प्रतीयते जी। तस्माद् वाक्य अग्रे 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 उपरि क्रियते तस्मात् वाक्य वैयर्थ्य तस्मात् वाक्य तस्मात् वाक्य वैयर्थ्य जी। तस्माद् वाक्य वैयर्थ्य परिहार परिहार परिहाराय एवं योजनीयम्। अपृथक सिद्ध धर्मतया ब्रह्म अनन्यत आनंदात् जगज्जन्मादिकम् उच्यमानं ब्रह्मणः संबंध विशेषेण तटस्थ लक्षणम् इत्यधीहि भगवो ब्रह्म इति उपक्रमैक वाक्य वाक्यता निर्वाहम् अभिप्रेत्य पूर्वानुवाके धर्मतयोक्त आनंदोपि भृगुणा लक्षणमुखेन ब्रह्मतया ज्ञात इत्यभेदोपचारेण आनंदो ब्रह्मेति विजानात् इति वाक्यं प्रवृत्तम् इति। एवञ्च प्रथम प्रवृत्तानंदवल्ली स्वरस प्रतीतार्थानुरोधात्। रामचंद्र महाभागा जी जी सन्ति सन्ति। आचार्य कमदेवी उन्होंने नारायण नारायण ये उपक्रमोपसंहार इत्यादीनि षड्लिंगानि षड्लिंगेभ्यः संपूर्णस्य तैत्तिरीय उपनिषत् जातस्य तात्पर्यग्रहणं भवति यद्वा प्रकरणमात्रस्य आचार्याणामेव प्रामाण्यमत्र स्यादेव आचार्य भृगुवल्ली आनंदवल्ली भृगुवल्ली तो प्रकरणमात्रं वर्तते येषां मते भृगुवल्ये ये भृगुवल्याम् अधि भगवो ब्रह्मेति भृगुरावै वारुणीः पितरम् उपसंसार इत्येव उपक्रमः आनंदे पर्यवसानो भवति उपसंहारस्तु तत्र आनंदरूपतायामेव क्रियते आचार्य। तो यदि आप उपक्रमोपसंहारयोः ऐक्य अनुरोधः ऐक्य आग्रहः तर्हि तु अभेदे पर्यवसानं भवति सत्यमाचार्य सत्यं। तर्हि अभेदे अमुक्तत्वम् आनन्दमयस्य अमुख्यत्वं पर्यवसीयते वस्तुतस्तु ब्रह्मणा आनन्दमयत्वेन प्रतीयमानस्य अभेदेन एव प्रतीयमानता स्यात् भेदे कथं भवितुम् अर्हति एकस्य। शाङ्करमते तु अमुख्यत्वम् एव तावत् मन्यते सत्यमाचार्य। किं तावत् प्राप्तम् अमुख्यत्वम् एव एतेन भृगुवल्ली आनन्दवत् पञ्चमपर्यायस्थत्वाद् आनन्दमयो ब्रह्म इत्यपि शङ्का निरस्ता भृगुवल्ली उक्तानन्दस्यापि धर्मानन्दत्वोपपादनम् इति भृगुवल्ली उक्त आनन्दस्यापि धर्म आनन्दत्व उपपादनात् एवं च अस्मिन् पक्षे मध्या अवयवत्वेन निरूपित आनन्दः प्रियमोदादिप्रायपाठात् सांसारिकसुखविशेष एव इति द्रष्टव्यम् एतस्यैव मात्राम् उपजीवन्ति इत्यादि। आगमिकानां मतम् एतत् भास्कररायेण ये तत्र किं स्वात्मानन्दलवीभूत ब्रह्माद्यानन्दसन्ततिः अस्य भाष्ये यद्वा क्वचित् अन्यत्र वर्तते अस्य बहु विस्तीर्णा व्याख्या विहिता आनन्दमयो ब्रह्म इत्युक्तम् इत्याशङ्क्य श्रुतिवद् अभेदोपचारेण इत्याह प्रतिष्ठाभूतात् प्रथमसूत्राद् अनुवृत्तं ब्रह्मपदं यः साध्यनिर्देशकम् अभिप्रेत्य एवं सूत्रगतिरुक्ता एवं सूत्रगति उक्ता यदि तु ईक्षति सूत्रात् नाशब्दम् इति एतस्य अनुवृत्तिरङ्गीक्रियते तदानीम् आनन्दमयः अशब्दं शब्देतर
शब्देतर ईक्षतेर्न शब्दम अत्र न अशब्द इत्यनेन भाष्यं न स्वीक्रियते श्रीकण्ठाचार्येण अशब्दम् इति पदेन प्रधानं न स्वीक्रियते। एवं शब्देतर प्रमाणा विषय इत्येव अर्थः स्यात्। तो तदानीम् आनन्दमय अशब्दं शब्देतर प्रमाण अविषयः ये उपरि सार्यताम् शब्देतर प्रमाण नहीं उच्येत ब्रह्मण आनंत्य प्रतिपादनार्थम तस्य जगद कारणत्व जगद कारणत्वादि प्रतिपादनं तत्प्रसंगात उपासनार्थम शिरः प्रभृति कल्पनीयम् इति स्थूलारुन्धति न्यायेन जीवस्यापि तर्हि तत् तथैवास्तु अनंत्य प्रतिपादनार्थम यहापि शैली एव वर्तते। तो जीवस्यापि तर्हि तत् तथैवास्तु अविशिष्टं विब्रह्मानन्दस्यैव जीवस्य अपि अपृथक् सिद्ध ब्रह्मधर्मत्वं तेन तद्गत जगत् कारणत्व प्रतिपादनस्यापि ब्रह्मानन्त्यो उपयोगित्वं समानमेव। परिच्छिन्नस्य जीवस्य कथं बहुभवन संकल्परूपं संकल्पपूर्वकं जगदुभय कारणत्वम् इति चेत् ब्रह्मविदः तस्य चित्तशक्ति विकासेन चित्तशक्तिद्वारकमेव हि ब्रह्मणोऽपि जगदुपादानत्वं। तो अत्र आगमिकानां पक्षः तथापि तद्वद पंचकृत्यानि करोति माया प्रमाता तद्वत्तेव पंचकृत्यानि करोति पंचकृत्यानि तत्रोक्तानि रज्ञवभासन बीजावस्थापन विलापन दस्तानि तत्र तद्वत् एव पंचकृत्यानि करोति। ये जीव अपि चित्तशक्ति विकासेन चित्तशक्ति द्वारकमेव ब्रह्मणोऽपि जगदुपादानत्वं ब्रह्मविदः चित्तशक्तेः विकासः भवति आदम सिद्धान्ते। तो चित्तशक्ति द्वारकमेव ब्रह्मणोऽपि जगदुपादानत्वं भवति ननु यदेश आकाश आनंदो न स्यादिति। तो एतावता येषां मतम्। अत्र उत्तरपक्षः यदेश आकाश आनंदो न स्यादिति प्रकृतस्य आनन्दस्य निर्तिशयम् उक्तभोग्य ब्रह्मानन्दत्वम् मुक्तं कथमयं जीवस्यात् इति चेत् न। तेषां पूर्वपक्षे शंका क्रियते यदि एष आकाश आनंदो न स्यात् प्रकृतस्य आनन्दस्य निर्तिशयम् उक्तभोग्य ब्रह्मानन्दत्वम् मुक्तं कथमयं जीवस्यात्। तो तत्र जीवः भवितुं न तो मन्ये उत्तर तत्र शङ्कालुना सम्यग् न अधिगतं। ब्रह्मविदः चित्शक्ति विकासेन तत्र जीवत्वम् एव न भवति। ज्ञानी जीवस्य परिच्छिन्नस्य जीवस्य बहुवचन संकल्प रूपत्वं जगदवय कारणत्वं तन्न भवति। कथं न भवति यतो हि ब्रह्मविदः स एव ज्ञानी जीवः ब्रह्मवेत्ता जीवः अस्य तु ईश्वर समान एव तस्य विभवः जायते समान स तु शिवतुल्यः पंचकृत्येषु समर्थः जायते। ननु यदेष आकाशानन्दो न स्यात् प्रकृतस्य आनन्दस्य नितिशयं मुक्त भोग्य ब्रह्मानन्दत्वमुक्तं कथमस्य जीवस्य स्यादिति चेत् न सो कामयद् इत्यादिना जीवस्य जगज्जन्म जीवनादि कारणत्व उक्त्या ब्रह्मानन्त्योपपादनानन्तरं सैषानन्दस्य मीमागुंसा भवति इत्यादिरपेक्षानुसारेण सोष्णुते सर्वान् कामान् इति मंत्र संक्षिप्य एवं वेद। तत्र ज्ञानी जीवः यस्य चित्शक्ति विकसित चित्शक्तिवान् ज्ञानी जीवः तत् चित्शक्ति द्वारेण ब्रह्मणः अपि तस्य सब्रह्म समानम् एव तस्य जगत्कर्तृत्वं भवति। सोष्णुते सर्वान् कामान् यद्यप्यत्र लोकवत्तु लीला कैवल्यम् अपरः जगद्व्यापारवर्ज्यम् अनेन सूत्रेण ते महर्षिवादरायणेन न स्वीकृतम्। मुक्तस्य एव जीवस्य तस्य चित्शक्तेः विकासः स्यात् न वा स्यात् किन्तु तस्य जगद् व्यापारः जीवस्य ज्ञानी जीवस्य न भवति ब्रह्मभावं प्राप्तस्यापि न भवति।
किन्तु यतोहि अत्र किञ्चित् आगमसिद्धान्तः अत्र अवश्यमेव एभ्यः प्रक्षिप्तम् अतएव आगमिकरीत्यापि अस्य विवेचनं क्रियते शिवार्कमणिदीपिकाकारेण तद्विषयत्वेपि मन्त्रवर्ण संक्षिप्त ब्रह्मविद्याफल विवरणरूपत्वलाभात् तद्विषयत्वे सत्यपि मन्त्रवर्ण संक्षिप्त ब्रह्मविद्या फलविवरणरूपत्व लाभात् तथा ही आनंदमय शब्दरूप एव स एव आनंदो मानुषादि प्राजापत्यंत जीववर्गे ब्रह्मणि च तारतम्येन अभिव्यज्यत इति सकल वैषयिक सुख कणिका महासमुद्रायमाण उक्त्या तस्य सर्वान् कामान् इत्यनेन सकल वैषयिकानंद समष्टि रूपतो उक्ति अर्हता तत्र दर्शिता भवति श्रवणं जी शिवमणि जी स्वामी जी न च तत्र मानुषादिषु भिन्ना भिन्ना एव आनन्दाः उत्तरोत्तरम् उत्कृष्टतया वर्ण्यन्ते विषय विशेष संपर्कादि प्रभव सुखरूपाणां मानुषादि आनन्दानां तत्सत्क्षण क्षणापवर्गितया सर्वेषाम् ऐक्य अयोगात् इति वाच्यम् तो एतत् शंका निराकरणार्थम् एव तु मानुषादिषु स एको मानुष आनंद इत्यादिना तत्तदानंदैक्यस्य अन्ते स यश्चायं पुरुषे यश्चासावादित्ये स एक इति पुरुषाभित्यशब्दोक्त योः मनुष्यदेव वर्गयोः जीववर्ग परब्रह्मणोः वा आनंदैक्यस्य प्रतिपादनात् आनन्दस्य ऐक्यमेव तावत् यश्च पुरुषे यश्चासावादित्ये यश्च आदित्यादि जीववर्गयोः और जीववर्ग परब्रह्मणोः आनंद यदानंदं भवति तस्य ऐक्यं प्रतिपादितम् एवं आनन्दमीमांसायाः पर्याय भेदे अपि एकानंद विषयत्व एव तस्याः सर्वकाम विवरणात् विवरण रूपा समंजसा भवति अन्यथा सर्वतीर्थाधिका गंगा इति वाक्यस्य अत्र उदाहरणं कथं न भविष्यति सर्वकाम शब्द विवरण रूपता समन सर्वकाम शब्दः सोष्णुते सर्वान् कामान् स ब्रह्मणा विपश्चिता तो तर्हि एव सर्वकामान् सह ब्रह्मणा विपश्चिता एवं ज्ञानी जीवः ब्रह्मणा सह सर्वकामान् अश्नुते अर्थात ब्रह्म सदृशं तस्य ऐश्वर्यं भवति यदो हि ब्रह्म तु आप्तकामः आप्तकामस्य का स्पृहा आप्तकामे स्पृहा न भवति तो एवं ब्रह्मभावं प्राप्तः ज्ञानी जीवः विकसित चित्शक्तिवान् यथा लिखति कः ये शिवार्कमणिदीपिकाकारः विकसित चित्शक्तिवान् भूत्वा ब्रह्मणा तस्य सर्वेऽपि कामाः पर्यवसीयन्ते न हि चिरकाल गंगा प्रवाह क्षालित अत्र उदाहरणं दीयते सर्वतीर्थ ये किं वर्तते न हि चिरकाल गंगा प्रवाह क्षालित कलंकम इंदुमंडलम इति इदम् एतस्याः मुखम् इति वाक्ये क्षालित कलंकत्वेन मुखं विशेष्यते ये अत्र किं दृष्टान्ते वैषम्यं स्यात् ये सर्वतीर्थ गंगा सर्वतीर्थान किमासीत् ये को आसीत् सर्वतीर्थाधिका गंगा इति सर्वतीर्थाधिका गंगा एक आसीत् को वर्तते सर्वतीर्थाधिका गंगा अत्र अस्ति स्वामी अन्यथा सर्वतीर्थाधिका गंगा इति वाक्यस्य युगपत् सर्वेषु तीर्थेषु स्नातं मनेन इति वाक्य विवरण रूपता एव उपचार निमित्त प्रदर्शन परतया नेतव्या स्यात् तथा सत्येव च अभ्यासादिति सौत्र हेतुरपि स्वारस्यं प्रतिपद्यते अभ्यासो हि गुणनमावर्तनम् अभ्यासो हि नाम गुणनम् आवर्तनम् अत्र आनंद भेद पक्षे ब्रह्मानंद आवर्त्यते
स एको ब्रह्मण आनंद इति सकृदेव तत्कीर्तना न च सकृत्कीर्त्यमानोऽपि शतगुणत्वेन अवतार्यते इति आवर्ध्यते जी जी आवर्त्यते इति अयमेव अभ्यास इति वाक्यम्। इति वाच्यं तत्र अभ्यासो यद् भवता प्रोक्तम् अभ्यासो हि गुणनम् आवर्तनम् तत्र अभ्यासः सकृत शतगुणत्वेन आवर्तनम् अभ्यासः कथं न भवति गुणनम् आवर्तनम् अभ्यासः किमर्थं भवति तो आनन्दवेदपक्षे ब्रह्मानन्दस्य आवर्तनं न भवति एको ब्रह्मण आनन्द इति सकृदेव कीर्तनं स एको ब्रह्मण आनन्द यद्वा श्रोत्रियस्य च कामः तस्य यः एको ब्रह्मणः य आनन्दः प्रजापति ब्रह्मणः आनन्दः स एव भौतिकस्य श्रोत्रियस्य अकामः तस्य न च सकृत् श्रोत्रियः ये अस्माकं पक्षे श्रोत्रियः यस्य समेषाम् उपनिषदां वेदानां ब्रह्मात्मैक्ये तात्पर्यम् इति यस्य दृढनिश्चयः जातः स भवति श्रोत्रियः अकामहतः प्रणिहितविहद एषणा त्रितयवतः लोकेषणा पुत्रेषणा वित्तेषणां परित्यज्य स भवति अकामहतः तस्य तादृशस्य यः आनन्दः स प्रजापति स मानुषम् आनन्दम् आरभ्य प्रजापतिपर्यन्तं ब्रह्मानन्दपर्यन्तं तस्य यदावत् भवति अत्र आवर्तनं किं नाम आवर्तनम् अभ्यासः किम् अभ्यासो हि गुणनमावर्तनम् तो अत्र अभ्यासः शतगुण आवर्तनं तत्र आवृत्तिः यत् शतगुणत्व शत ते ये शतं प्रजापतिरानन्द इत्यादि तारतम्येन शतगुणत्वेन कीर्तनं अभ्यासः भवति इति न वाच्यम् कथं न वाच्यं ते ये शतं प्रजापतिरानन्द इति प्रजापत्य आनन्दस्य एव शतगुणत्वेन कीर्तनात् बुद्धिकल्पनया शतधा आवर्तितेन प्रजापत्यानन्देन ब्रह्मानन्दस्य अभेदमात्रं हि उत्कर्षज्ञापनार्थम् औपचारिकं व्यपतिष्यते तत् औपचारिकं मनुष्यम् आनन्दम् अपेक्ष्य उत्तरोत्तराणाम् आनन्दं शतगुणिकम् अधिकमधिकं भवति एवं तस्य ब्रह्मानन्दस्य वैशिष्ट्यम् उत्कर्षज्ञापनार्थम् औपचारिकं व्यपदिश्यते स एको ब्रह्मणानन्द इति तत् ब्रह्मानन्दः शतगुणत्वेन आवर्तते तत्र आनन्दस्य ब्रह्मानन्दपर्यन्तं तु उत्तरोत्तरं शतगुणितम् एकशतगुणितम् इति कृत्वा उत्तरोत्तरं तस्य उत्कर्षः ज्ञाप्यते किन्तु ब्रह्मानन्दादिकं किमपि न भवति अत एव ततः ब्रह्मानन्दः गुणत्वेन न आवर्तते कथं नाम तस्य उदाहरणं दीयते चिरकालगङ्गाप्रवाह क्षालितकलङ्कम् इन्दुमण्डलम् इत्येतस्य मुखम् इति वाक्ये क्षालितकलङ्कत्वेन मुखं विशेष्यते किन्तु चिरकालगङ्गाप्रवाहेन येन मुखं क्षालितं तादृशं तस्य मुखं कीदृशं वर्तते इन्दुमण्डलम् इदम् इन्दुमण्डलसदृशं तस्य मुखं जातम् इति वाक्ये क्षालितकलङ्कत्वेन मुखं विशेष्यते ये क्षालितकलङ्कमुखे ये मुखात् नीलं न वेति चक्रुः ये वेदे वाक्यं वर्तते आत्मज्ञः नैनां कृते कृताः नैनं कृता कृते तपतः नैनं कृता कृते तपतः किमहं साधु न गर्वं किमहमसाधु करवं मुखात् नीलं न वेति चक्रुः तस्य मुखनीलं आत्मज्ञस्य न भवति एवमेव यः गंगायाम् अवगाहते स्पर्शन आचमन और मुख प्रक्षालनादि तस्य मुखकान्तिः वर्तते तदुत्कर्षज्ञापनार्थम् औपचारिकं व्यपदिश्यते एवं च यदि आनन्दभेदः तदानीम् अभ्यासादिति हेतुरसिद्धः स्यात् आनन्दाभ्यासमात्रस्य शतगुणत्वेन तदभ्यासस्य वा हेतुमाणकं जीवरूपं न भवति यथा जीवस्य अणुत्व बृहत्व तत्र आनन्द तारतम्येन न्यूनातिरेक तारतम्येन
सातिशयत्वादिभेदेन जीवस्वरूपं तन्न भवति। अभेदोपचारं विना साध्यनिर्देशो जीवस्वरूपं न भवति इति अभेदोपचारं विना साध्यनिर्देशो लभ्यते। किंतु ब्रह्मानंद इति सिद्धांत साध्य प्रदर्शनार्थं यत्नः कार्यः। कार्यः अस्मिन् पक्षे तु अधिकरणस्य एवं संशयः जगत्कारणम् आनन्दमयो जीवः उत ब्रह्मानन्दरूपा चिच्छक्तिः इति। संशयः किं? जगत्कारणम् आनन्दमयो जीवः उत ब्रह्मानन्दरूपा चिच्छक्तिः। चित्शक्तिः इति। जी। कुतः संशयः प्राप्तम्? कुतोऽयं संशय इति चेत् उच्यते आनन्दमयः तावत् जगज्जन्मादिकारणत्वेन प्रतिपन्नः तं प्रकृत्या शोकामयते इत्यादि आम्नात् न च तत्र स इत्यनेन ब्रह्मपुच्छं प्रतिष्ठा इत्यादौ प्रकृतस्य ब्रह्मणः परामर्शः संकल्पनीय। पूर्वमेव शास्त्रार्थः प्रवृत्तं निष्कृष्टं च अस्मदादिभिः ब्रह्मपुच्छं प्रतिष्ठा इत्यादि ब्रह्मपदम् आगच्छति तत् तस्य अत्र प्रसङ्गः नास्ति। जी। तस्य नपुंसक लिंगेन असाधारण शब्देन आनंदमय अवयवत्व वेदन विशेषणताभ्यां प्रधानत्वेन च निर्दिष्टत्वात् पुल्लिंगेन ससाधारण शब्देन सप्रधानतया निर्दिष्टे आनंदमये प्रकृते विद्यमाने तत्परामर्शायोगात्। एवञ्च तस्माद्वा एतस्मात् इति इत्यादि उपक्रमगत कारणत्व प्रतिपादनमपि तद्विषयं पर्यवस्यति। स च आनन्दमयो न ब्रह्मणः तद अवयवत्वेन निरूपितत्वात् नहि अस्य अयम् अवयव भेदव्यवहारावलम्बनं किञ्चित् विशेषं विना तस्यैव तदवयवत्वेन निरूपणं संगच्छते। एवं सति तस्माद्वा एतस्मात् आनन्दमयो न ब्रह्मणः तदवयवत्वेन निरूपितत्वात्। जी। आनन्दमयः ब्रह्मण कथं नहीं ब्रह्मणः तदवयवत्वेन निरूपितत्वात् नहि अस्य अयम् अवयव इति भेदव्यवहारावलम्बनं किञ्चित् विशेषं विना तस्यैव तदवयवत्वेन निरूपणं संगच्छति। आनन्दमयस्य ब्रह्म आनन्दमयः ब्रह्मणः अवयवः ब्रह्म और आनन्दमय इत्यनयो अवयवी भावः अत्र भेदव्यवहारावलम्बनं किञ्चित् विशेषं विना तस्यैव तदवयवत्वेन निरूपणं न संगच्छते। एवं सति तस्माद्वा एतस्मादित्यत्र प्रकृतपरामर्शिना सर्वनाम्ना यो वेदनिहितायां गुहायां परमे व्योमनि इति मंत्रे प्रकृतिषु परमव्योमस्थ ब्रह्म तद्वेदित्रिषु ब्रह्मणः परामर्शा योगात्। पुरा विप्रोक्तं परमव्योम ये स्थूलाकाशात् उत्कृष्ट परामर्शेण परामर्शतया परमव्योम इति पदं वेदे आगच्छति। द्वयोर्मध्ये यदि परमव्योम हृदयावच्छिन्नो भूताकाशः तदा तस्य शोकामयते इत्युक्त बहुभवन संकल्पवत्वस्य आत्मना आकाशसम्भूत इत्युक्त आत्मश्रुत्याकाश कारणत्वयोः च असंभवात् तस्य परामर्शायोगे सति ब्रह्मविदेव तेन परामर्शनीय इति स एव जगज्जन्मादिकारणम् आनन्दमय इति तत्र मेड विकारार्थ प्रायपाठानुसारेण विकारार्थ इति च प्राप्नोति चकारेण। जी। यद्यपि तद् पुरा विकारार्थं पुरा निरस्तम् इदानीं चकारेण विकारार्थ इति च प्राप्नोति। जी। ब्रह्मविदेव तेन परामर्शनीय केन शोकामयत आत्मनाकाशः सम्भूता इति आत्मशुद्ध्या आकाशकरणत्वश्च करणत्वयोः असंभवात् जी। तस्य परामर्शयोगे सति ब्रह्मविदेव तेन परामर्शनीय। ये ब्रह्मविदेव तस्य ब्रह्मवेत्तुः आगमशास्त्रेऽपि
ब्रह्मवित् एव तेन परामृश्यते इति एव स एव जगज्जन्मादिकारणं ब्रह्मवेत्ता तत्र ज्ञानी जीवः केषाञ्चित् मते वेदान्त अद्वैत सम्प्रदाय एव ज्ञानी जीवः भवति किं नाम चित्शक्ति विकासेन यदा पुरा प्रोक्तं चित्शक्ति विकासेन तस्यैव जीवस्य जगज्जन्मादि कारणम् आनन्दमय इति तत्र मयड विकारार्थं प्राय पाठानुसारेण विकारार्थं च प्राप्नोति यदि परम व्योम ब्रह्मानंद रूपा चिच्छक्तिः तदा परम व्योम्नः चिच्छक्ति रूपत्वेन प्रसिद्धस्य अनन्त्यवद् गुहावच्च व्याख्यातव्यत्वेन तप्ते पयसि दध्यानेति स वैश्वा देव्याम् आमिक्षा आमिक्षा इत्यत्र पयस इव सप्तमी निर्दिष्टत्वेपि आमिक्षा किं भवति आमिक्षा पनीर् भवति वा समीचीनम् आमिक्षा पनीर् भवति तप्ते पयसि उष्ण दुग्धे उपरिष्टात् दधि निक्षिप्य यद् भवति तस्य नाम आमिक्षा वैश्वदेव कस्मिंश्चित् यज्ञे हूयते आमिक्षा जी सप्तमी निर्दिष्टत्वेपि प्राधान्यात् तस्य परामर्श इति स यदि तप्ते पयसि दधि निक्षिप्यते तो दुग्धम् अधिकं भवति और दधिर्वादिकं भवति समानं वा भवति इति सप्तम्या निर्णीयते पयसि इति उक्ते सति दुग्धस्यैव आधिक्यम् प्राधान्यात् तस्य परामर्श इति स एव चिच्छक्तिः आनन्दमयः तत्र मयड् प्राचुर्यार्थ इति च प्राप्नोति एवं स्थिते पूर्वपक्षः अस्मात् इत्यनेन ब्रह्मविदो जीवस्य परामर्श इति युक्तम् तस्य प्रथमा निर्दिष्टतया प्राधान्यात् न च परमव्योम्नोऽपि व्याख्यातव्यत्वेन अर्थप्राधान्यम् अस्ति इति वाच्यम् व्योम्नो भूताकाशतया प्रसिद्धस्य व्याख्यातव्यत्वाभावात् ये पूर्वपक्षस्य आदौ प्रतिज्ञा भवति प्रतिज्ञायाः उपोद्बलकत्वेन वादिना यत् प्रत्याक्षेप्यते तत्पूर्वमेव परिकल्प्य तस्य समाधानं कृतं ब्रह्मणो ब्रह्मविदो जीवस्य परामर्शः युक्तं पूर्वपक्षः कथं युक्तः तो यदि पूर्वमेव तस्य प्रथमा निर्दिष्टतया प्राधान्य अच्छा न च परम व्योमनोऽपि अत्र स ब्रह्मविदाप्नोति परं ब्रह्मविद् जीवः तस्मिन् एकवचनं वर्तते परमे व्योमनि तत्र किं वर्तते सप्तमी सप्तमी इत्यस्य तप्ते पयसि दध्यानयति सा वैश्वदेवामिक्षा इत्यत्र तप्ते पयसि सप्तम्या प्राधान्यं भवति एवमेव आनन्दस्य प्राधान्यं न च परमव्योमनोऽपि व्याख्यातत्वेन अर्थप्राधान्यम् अस्ति इति वाच्यम् परमव्योम्नो अग्रे व्याख्यातव्यत्वेन अर्थप्राधान्यं नास्ति इति न वाच्यम् पुरा आमिक्षा तप्ते पयसि दध्यानयति इति उदाहरणेन पयः स्थानीये आनन्दस्य परमव्योमस्य पयः स्थानीयस्य परमव्योम्नः दधिस्थानीयस्य आनन्दमयात् उत्कृष्टत्वं प्राधान्यत्वं प्रतिपादितं तन्न वक्तव्यं व्योम्नो भूताकाशतया प्रसिद्धस्य व्याख्यातव्याभावात् व्योम्नः भूताकाशतया प्रसिद्धस्य तत्र व्याख्यानं नास्ति व्योम्नः भूताकाशतया व्याख्यातव्याभावात् परमव्योमस्य भूताकाशतया व्याख्यातव्यं व्याख्यातव्यत्वाभावात् अर्थप्राधान्यं नास्ति इति न वाच्यं प्रश्नम् तो कथं नास्ति व्योम्नो भूताकाशतया प्रसिद्धस्य व्याख्यातव्यत्वाभावात् यदि व्योम्नः भूताकाशतया प्रसिद्धस्य व्याख्यातव्यत्वं नास्ति तर्हि परमव्योम्नः
प्राधान्यं सिद्ध्यति। जी। अर्थप्राधान्यं वर्तते। न ये तु पूर्वपक्षस्य एव प्रतिज्ञायाः अपोद्बलकत्वेन द्वितीया युक्तिः। हेतुः न च तत्परमत्वविशेषणेन प्रसिद्ध आकाशात् अन्यत् अवसीयत इति वाच्यम्। परमतत्त्वविशेषणे परमत्वविशेषणं परमे व्योमनि अस्मिन् परमपदं यदा गच्छति तस्य विशेषेण प्रसिद्धाकाशात् अन्यत् ये परमव्योम भूताकाशः न भवति इति न वाच्यम्। जी। प्रसिद्धस्यैव भूताकाशस्य हृदयावच्छिन्नावकाशरूपस्य ब्रह्माभिव्यक्तिस्थानत्वेन उत्कृष्टतया परमत्वविशेषणो भवत्येः। हृदयावच्छिन्न आकाशरूप तत्र ये मठाकाशः घटाकाशः तत्र घटाकाशः वर्तते, घटावन्तर्वर्ती मठाकाशः वर्तते और एवमेव आकाशः परमाकाशः एव आकाशानां तारतम्येन भूताकाश एव हृदयावच्छिन्न अवकाशरूप अवकाशः आकाशो अवकाशः जी। आकाश एव अवकाशः हृदयावच्छिन्न आकाशरूपस्य ब्रह्माभिव्यक्तिस्थानत्वेन उत्कृष्टतया विशेषण उपपत्तेः। हृदयाकाश इत्यनेन परमे व्योमनि हृदय परमव्योम परमे व्योमनि यो सोष्णुते सर्वान् कामान् यो वेद निहितं गुहायां हृदय गुहायां निहितं यः परमाकाशः परमव्योम्नीति पदेन यत् श्रुत्या निर्दिश्यते तत्तु भूताकाश एव। जी। तृतीयं न च यदेष आकाश आनन्दो न स्यात् इत्यत्र प्रकृतानन्दपरामर्शिना सर्वनामना आनन्दशब्देन च आकाशशब्दस्य समानाधिकरण्यात् मन्त्रोक्तं परमव्योम एव तस्माद् वा इत्यस्माद् इत्यत्र तदेतत् शब्दाभ्यां परामर्शपूर्वं परामर्शपूर्वक आनन्दमय इति निर्दिष्टम् अवशीयते इति वाच्यम्। इति वाच्यम्। तत्र आकाशशब्दस्य परमे व्योमन् इत्यस्यैव सप्तम्यन्तत्वोपपत्तेः। अस्ति हि हृदयाकाशे जीवस्यापि अवस्थानप्रसिद्धिः। अस्ति हि तस्य को ह्येवान्यात् कः प्राण अन्या जी इत्युक्तचेष्टा श्वसनहेतुत्वम्। यदि आनन्दमयो जीवः न ब्रह्मानन्दरूपं परमव्योम किमर्थं इह तत्प्रतिपादनं न विज्ञानमय पर्यायवत् गुहारूपतया तस्य गुहान्तर्गत व्योमस्य अंगीकारात् स्थितत्वाङ्गीकारात्। जी। न च प्रसिद्धस्यैव एकस्यैव अस्य शैली वर्तते। आदौ प्रसिद्धस्यैव भूताकाशस्य हृदयावच्छिन्नाकाशरूपस्य ब्रह्माभिव्यक्तिस्थानत्वेन उत्कृष्टतया परमत्वविशेषणोपपत्तिः। केवलं भूताकाशे हृदयावच्छिन्न आकाशः इति प्रतिज्ञा वर्तते। तस्य उपोद्बलकत्वेन वादिना किम् उच्यते तत्पूर्वमेव परिकल्प्य सर्वापि शङ्काः समाधीयते। ये न च एवं वाच्यं न च एवं न वाच्यम् एवमपि न वाच्यम् अस्य न च प्रसिद्धस्य तस्य स्वरूपतो व्याख्यातव्यता अस्ति। यत्पुरा प्रोक्तं ब्रह्मानन्दस्य स्वरूपव्याख्यातव्यता वर्तते तत् प्रसिद्धस्य तस्य स्वरूपतो व्याख्यातव्यता नास्ति। प्रसिद्धश्रुतिवचोऽपि तत् सम्यक् स्फुटतया प्रतिभाति आनन्दमयस्य ब्रह्मानन्दत्वेव किमर्थं तस्य कारणत्वादिप्रतिपादनं शिरपुच्छादिकल्पनं च। आनन्दमयस्य ब्रह्मानन्दत्वेव यदि आनन्दमय तत्र ब्रह्मानन्द एव तस्य जगत्कारणत्वादिप्रतिपादनं शिरपुच्छादिकल्पनायाः किं प्रयोजनम्? जी। यदि उच्येत यदि किं प्रयोजनं तस्य एवं प्रयोजनं ब्रह्मण आनन्दप्रतिपादनार्थं तस्य जगत्कारणत्वादिप्रतिपादनं तत्प्रसङ्गात् उपासनार्थं शिरप्रवृत्तिकल्पनम् इति जीवस्यापि तर्हि तथैव अस्तु। उपासनार्थमेव जीवस्यापि यत् तिप्पिर इत्यादि रूपेण तस्य कल्पना स्यात्। शिरः
उत्तरपक्षः पूर्वपक्षः शिरः पूर्वपक्षः दक्षिणपक्षः उत्तरपक्षः दक्षिणपक्षः उच्चम् इत्यादि कल्पना जीवस्यापि तथैव स्यात्। अविशिष्टं हि ब्रह्मानन्दस्यैव जीवस्य अपि पृथक् सिद्ध ब्रह्म धर्मत्वम्। ब्रह्मानन्दस्य एव जीवस्य अपि अपृथक् सिद्ध ब्रह्मधर्मत्वम्। ये ब्रह्मधर्मत्वं जीवे भवति तत्र संसर्गाध्यासेन तत्र सत्तास्फूर्त्यादीनाम् आधानं जीवे भी भवति चिदाभासे भी अनुकूलं भवति। तेन अत्र अस्य मते जीवाभासः चिदाभासः वा न कल्प्यते। जीवः द्विप्रकारे एव एकस्तु ज्ञानी जीवः ब्रह्मज्ञजीवः यस्य चित्सख्यैर्विकासः जातः अपरः साधारणः कर्ता भोक्ता विभो अणोः संसारी जीवः। तेन तद्गतजगत्कारणत्व प्रतिपादनस्यापि ब्रह्मानन्त्योपयोगित्वं समानमेव। परिचिन्नस्य जीवस्य कथं बहुभवनसङ्कल्पपूर्वकं जगदुभयकारणत्वम् इति चेत् ब्रह्मविदः तस्य शक्तिविकासेन चिदशक्तिद्वारकम् एव प्रपणोऽपि जगदुपादानत्वम् जी परिचिन्नस्य जीवस्य तेन इदानीं सम्पूर्णम् आहत्य पिण्डार्थः उपन्यस्यति पूर्वपक्षस्य। एतावता पूर्वपक्षः चलति। पूर्वपक्षिणा एव किं स्वमनसा आक्षेपं परिकल्प्य तस्य समाधानं क्रियते। तेन तद्गतजगत्कारणत्वप्रतिपादनस्यापि ब्रह्मानन्त्य उपयोगित्वं समानमेव। परिचिन्नस्य जीवस्य कथं बहुभवनसङ्कल्पपूर्वकं जगदुभयकारणत्वम् इति चेत् ब्रह्मविदस्तस्य चित्शक्तिविकासेन चित्शक्तिद्वारकम् एव हि ब्रह्मणोऽपि जगदुपादानम्। अस्य एकवारं पुरापि आगतः। ननु यदेष आकाशो आकाश आनन्दो न स्यात् इति प्रकृतस्य आनन्दस्य निर्दिशयम् उक्तभोग्यब्रह्मानन्दत्वमुक्तं कथम् अयं जीवः स्यात् इति चेत् न। तो यदेष आकाश आनंदो न स्यात् और तो क्यों प्रकृतस्य आनन्दस्य निर्दिशयम् उक्त भोग्य ब्रह्मानन्दत्वम् उक्तम्। ब्रह्मानन्दस्य एव परमत्वं प्रोक्तं। कुत अस्य यदि तस्य जीवत्वमेव न स्यात्। ये जीवत्वेपि शिरः पक्षपुच्छ इत्यादि कल्पना यथा ब्रह्मणा तथा एव जीवस्यापि कथं न भवति। तो अनेन उक्तं जीवस्य अपि भवितुम् अर्हति, किन्तु तस्य आनन्दस्य आनन्दमयस्य जीवत्वं तु न सिद्ध्यति, तावत् न सिद्ध्यति। यदेष आकाशो आनन्दं न स्यात् इति प्रकृतस्य आनन्दस्य निदिशयम् उक्तभोग्यब्रह्मानन्दत्वम् उक्तं। कथं तर्हि तु तस्य जीवत्वमेव नावशिष्येत। कथम् अस्य जीवः स्यात्? जीवः स्यात् इति कथम् अयं जीवः स्यात्? जीवः न भवितुमर्हति। सुकामयत इत्यादिना जीवस्य जगज्जन्म जीवनादिकारणत्वोक्त्या ब्रह्मानन्त्योपपादानन्तरं सैषानन्दस्य इत्यादिरपेक्षानुसारेण सोष्णुते सर्वान् कामान् अब्रह्मणा विपश्चित इति अग्रे पठ्यताम्। जी स ब्रह्मणा विपश्चिता इति स ब्रह्मणा विपश्चिता इति सोष्णुते सर्वं मंत्र संक्षिप्त फल विवरण रूपतया तत्र आनंद शब्दस्य प्रगतानंद परत्वाभावात् तस्मात् जगत कारणम् आनंदमयो जीव एव अत्र अतिव्याप्तं ब्रह्म लक्षणम्। यत् पुरा प्रोक्तं तत्र ब्रह्मस्य तत्र ब्रह्मणापि एवं लक्षणं स्यात्, तर्हि जीव एव कथं नास्ति? तत्र जीवे आनंदमयो जीव एव इति तत्र ब्रह्मलक्षणम् अतिव्याप्ति, ब्रह्मलक्षणस्य अतिव्याप्तिर्भवति। ब्रह्मलक्षणस्य तत्र यतो वायुमानि भूतानि इत्यादि वा लक्षणानि सत्यज्ञानानन्तं ब्रह्म इत्यादि लक्षणानां यद्वा निहितं गुहायाम् इत्यादि लक्षणस्य आनन्दमय शब्दस्य अच्छा तद्विषयत्वे आनंद शब्दस्य प्रकृतानंद परत्वे प्रतीयमाने
तत्यागा योगात्। अतिव्याप्तिः यदि भवति ब्रह्मलक्षणस्य जीव एव इति उक्ते जीवे अतिव्याप्तं ब्रह्मलक्षण इति एवं प्राप्ते सिद्धान्तः एतावता पूर्वपक्षः आसीत्। श्रवणं जी पूर्वपक्षे अपि अतीव धुरन्धरः वर्तते। जी अनेन आनन्दमयस्य मुख्यत्वम् और जीवस्य एव तत्र चित्शक्ति विकसित चित्तशक्तिवतः जीवस्य एव जगजन्मादि हेतुत्वं साधयितुम् अनेन सर्वविधापि युक्तयः प्रस्तुतः। जी तो आनंदमयो ब्रह्मानंद रूपा चित शक्ति ही जी एवं प्राप्ते सिद्धांतः आनंदमयो ब्रह्मानंद रूपा चित शक्ति ही मानुषादि ब्रह्मांतेषु उत्तरोत्तर शतगुणत्वेन अभ्यस्तत्वात् जीवस्य तथा भूत आनंदत्वा अयोगात् इत्येव अत्र आनंदमये ब्रह्मलक्षणस्य अतिव्याप्तिः भवति। जीवत् सति जीवत्वे जीवे अतिव्याप्तिः जी न चायम् अभ्यासो यदेष आकाश आनंदो न स्यादिति प्रकृतानंदमय रूप आनंद विषयो न भवति इति वाच्यं, किन्तु एवमेव वक्तव्यं यत् अयमभ्यास यदेष आकाश आनंदो न स्यादिति प्रकृतानंदमय रूप आनंद विषयः भवति इत्येव वक्तव्यम् इत्येव वाच्यम्। जी कथम् आनंद शब्दस्य प्रकृतानंदपरत्वे प्रतीयमाने तत्यागा योगात्। आनंद शब्दस्य प्रकृत आनंद परत्वे या प्रतीतिः भवति तस्य त्यागः न शक्यते। प्रकृतानंदमय रूप आनंद विषयः न भवति इति न वाच्यं, किन्तु यतो हि तस्य प्रकृतानंद परत्वे प्रतीयमाने आनंद शब्दे आनंद शब्दस्य तत्र त्यागः न शक्यते। तद्विषयत्वेपि मंत्र वर्ण संक्षिप्त ब्रह्म विद्या फल विवरण रूपत्व लाभात्। तो तर्ह्येव अस्य किं वर्तते मांत्र वर्णिकमेव च गीयते गीयते। तो तद्विषयत्वेपि तत्र केवलं युक्त्या एव एतावता साधितम्, किन्तु सूत्रे किं वर्तते मंत्र वर्ण संक्षिप्त ब्रह्म विद्या फल विवरण रूप ब्रह्म विद्यायाः यत् फलं ब्रह्मविदाप्नोति परम पुरा ये मूले वर्तते न वा तद्विवरण रूपत्वलाभात्। तथा ही आनंदमय शब्द रूप एव आनंदो मानुषादि प्राजापत्यंत जीव वर्गे ब्रह्मणि च तारतम्येन विभज्यत इति सकल वैषयिक सुख कणिका महासमुद्रायमाण माणत्व उक्त्या तस्य सर्वान् कामान् इत्यनेन सकल वैषयिक आनंद समष्टि रूपता उक्तता रहता दर्शिता भवति। आनंदमय रूप एव अत्र वैषयिक सुख कणिका महासमुद्रायमाणः वैषयिक सुख चंदन वनितादि तत्र विषेन्द्रिय सन्निकर्ष जन्य आनंदस्य सुखस्य तत्सर्वं कणिका स्थानीयत्वम् और महासमुद्रं भवति। महासमुद्रायमाणः किम् आनंदमय एव। जी तो इतः अग्रे अस्य ये पूर्वपक्षः अस्य बहु क्लिष्टं वर्तते। जी स्वामी चरण पूर्वपक्षिणा स्व सिद्धान्तस्य उपोद्बलकत्वेन या काचन उक्तयः तत्पूर्वमेव ते वादिना किम् आशङ्क्यते इति पूर्वमेव न च एवं भवति इति वक्तव्यं। तस्य तत्र पञ्चाधिकाः जी युक्तयः दीयन्ते स्वमतस्य साधकत्वेन, किन्तु सिद्धान्तः अत्र भवति आनन्दमयो ब्रह्मानन्दरूपा चित्शक्तिः मानुषादिब्रह्मान्तेषु उत्तरोत्तरशतगुणत्वेन अभ्यस्तत्वात् जीवस्य तथा भूत आनन्दत्वा योगात्। सा ब्रह्मानन्दरूपा चित्शक्तिरेव आनन्दमय। जी अतु जीवः नास्ति, जीवस्य तथा भूत आनन्दत्वा योगः कथम्? जीवस्तु वराकः अणोः कर्ता भोक्ता सुखी दुःखी संसारी वर्तते। जी
यद् ब्रह्मलक्षणानां तत्र अतिव्याप्तिर्न भवति, तत्र ब्रह्मधर्मस्यपि अतिव्याप्तिर्भवति ब्रह्मणः ब्रह्मकत्वात् ब्रह्मत्वादिधर्माणां तत्र अत्र अतिव्याप्तिः भवति जीवे जीवे यद्वा जीवस्य जगज्जन्मादिहेतुत्वे अतिव्याप्तिर्भवति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततम् पंचकृत्य विधायिने चिदानंद घन स्वात्म